श्रीमते रामानुजाय नमः। श्रीमते निगमान्त महादेशिकाय नमः। स्वामी देशिकन अनुगृहीत श्री गोपाल विंशतिः श्रीमान् वेंकटनाथार्य कवितार्किक केसरी वेदांताचार्य वर्यो मे सन्निधत्तां सदा हृदि वन्दे वृन्दावनचरं वल्लवी जनवल्लभं जयन्ती सम्भवं धाम वैजयन्ती विभूषणम् वन्दे बृन्दावनचरं वल्लवी जनवल्लभं जयन्ती सम्भवं धाम वैजयन्ती विभूषणम् वाचं निजान्तरसिकां प्रसमीक्षमाणः वक्त्रारविन्दविनिवेशितपाञ्चजन्यः वर्णत्रिकोणरुचिरे वरपुण्डरीके बद्धासनो जयति वल्लभ चक्रवर्ती आम्नाय गन्धिरुदित स्फुरितादरोष्टम् आस्राविलेक्षणमनुक्षणमन्दहासं गोपालडिम्बवपुषं कुहनाजनन्याः प्राणस्तनन्दयमवैमि परं पुमांसम् आविर्भवद्वनिभृताभरणं पुरस्तात् आकुञ्चितैकचरणं निभृतान्यपादम् नग्नानिमन्तमुकरेण निबद्धतालं नाथस्य नन्दभवने नवनीतनाट्यं हर्तुं कुम्भे विनिहितकर स्वादुहय्यङ्गवीनम् दृष्ट्वा धामग्रहणचटुलां मातरं जातरोषां पायादीशत् प्रचलितपदो नापगच्छन्न तिष्ठन् मिथ्याघोप सपदि नयने मीलयन् विश्वगोप्ता व्रजयोषित् अपाङ्गवेदनीयं मधुराभाग्यमनन्य भोग्यमीढे वसुदेव वधुस्तनन्दयं तत् किमपि ब्रह्म किशोर भावदृश्यम् परिवर्तितकन्दरं भयेन स्मितपुल्लादरपल्लवं स्मरामि विटपित्वनिरासकं कयोश्चित् विपुलोलूकलकर्षकं कुमारं निकटेषु निशामयामि नित्यं निगमान्तैत अधुनापि मृग्यमानम् यमलार्जुन दृष्टबालकेलिं यमुना साक्षिक यौवनं युवानं पदवीम् अदवीयसीं विमुक्तेः अटवी सम्पदमम्बुवाहयन्ती अरुणादरसाभिलाष वंशां करुणां कारणमानुषीं भजामि अनिमेष निषेवनीयमक्ष्णोः अजहद्यौवनमाविरस्तु चित्ते कलहायितकुन्तलं कलापैः करुणोन्मादकविभ्रमं महो मे अनुयायि मनोज्ञवंशनालैः अवतु स्पर्शितवल्लवी विमोहैः अनगस्मितशीतलैरसौ माम् अनुकम्पा सरित् अम्बुजैरपाङ्गैः अधराहितचारुवंशनालाः मकुटालम्बि मयूरपिञ्चमालाः हरिनीलशिलाविभङ्गनीलाः प्रतिभासन्तु ममान्तिमप्रयाणे अखिलान् अवलोकयामि कालान् महिलादीनभुजान्तरस्य यूनः अभिलाषपदं व्रजाङ्गनानाम् अभिलापक्रमदूरमाभिरूप्यम् हृदि मुग्धशिखण्डमण्डनो लिखितकेन ममैष शिल्पिना मदनातुरवल्लवाङ्गना वदनाम्बोजदिवाकरो युवा महसे महिताय मौलिना विनतेनाञ्जलिम् अञ्जनद्विषे
कलयामि विमुग्धवल्लवी वलयापाशितमञ्जुवेनवे जयति ललितवृत्तिं शिक्षतो वल्लवीनां शिथिलवलयशिञ्जा शीतलैर्हस्ततालैः अखिल भुवन रक्षा गोपवेशस्य विष्णोः अधरमणिसुधायाम् अंशवान् वंशनालः चित्राकल्पश्रवसि कलयन् लाङ्गलीकर्णपूरम् बर्होत्तंसः स्फुरितचिकुरो बन्धुजीवं ददानः कुञ्जाबद्धाम् उरसि ललितां धारयन् हारयष्टुं गोपस्त्रीणां जयति कितव कोऽपि कौमारहारी लीलायष्टिं करति सलये दक्षिणे न्यस्य धन्याम् अंसे देव्या पुलकरुचिरे सन्निविष्टान्यबाहुः मेघश्यामो जयति ललितो मेखला दत्तवेणुः कुञ्जापीडस्फुरितचिकुरो गोपकन्या भुजङ्गः प्रत्यालीड स्थितिमगताम् प्राप्तगाढङ्गपालिं पश्यादीशन् मिलितनयनां प्रेयसीं प्रेक्षमाणः वस्त्रायन्त्रप्रणिहितकरो भक्तजीवातुरव्यात् वारी क्रीडा निबिडवसनो वल्लवी वल्लभो नः वासो हृत्वा दिनकरसुता सन्निधौ वल्लवीनां लीलास्मेरो जयति ललिता मास्तितः कुन्दशाखां सव्रीढाभिस्तदनुवसने ताभिरभ्यर्थमाने कामी कश्चित् करकमलयोत् अञ्जलिं याचमानः इति अनन्यमनसा विनिर्मितां वेङ्कटेशकविना स्तुतिं पठन् दिव्यवेणुरसिकं समीक्षते दैवतं किमपि यौवतप्रियम् इति अनन्यमनसा विनिर्मितां वेङ्कटेशकविना स्तुतिं पठन् दिव्यवेणुरसिकं समीक्षते दैवतं किमपि यौवतप्रियम् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः इति श्रीगोपालविंशतिः समाप्ता।